श्री अमरसिंहविरचितं नामलिङ्गानुशासनम् तृतीयं काण्डम् वर्गभेदाः विशेष्यनिघ्नैः सङ्कीर्णैः नानार्थैरव्ययैरपि लिङ्गादिसङ्ग्रहैर्वर्गाः सामान्ये वर्गसंश्रयाः। परिभाषा स्त्रीदाराद्यैर्यद्विशेष्यं यादृशैः प्रस्तुतं पदैः गुणद्रव्यक्रियाशब्दाः तथा स्युस्तस्य भेदकाः। अथ विशेष्यनिघ्नवर्गः। सुकृती पुण्यवान् धन्यः महेच्छस्तु महाशयः हृदयालुः सुहृदयः महोत्साहो महोद्यमः प्रवीणे निपुणाभिज्ञ विज्ञनिष्णातशिक्षिताः वैज्ञानिकः कृतमुखः कृतीकुशल इत्यपि पूज्यः प्रतीक्ष्यः सांशयिकः संशयापन्नमानसः दक्षिणीयो दक्षिणार्हः तत्र दक्षिण्य इत्यपि स्युर्वदान्यस्थूललक्ष्यदानशौण्डा बहुप्रदे जैवातृकस्यादायुष्मान् अन्तर्वाणिस्तु शास्त्रवित् परीक्षकः कारणिकः वरदस्तु समर्थकः हर्षमाणो विकुर्वाणः प्रमना हृष्टमानसः दुर्मना विमना अन्तर्मना स्यादुत्क उन्मनाः दक्षिणे सरलोदारौ सुकलो दातृभोक्तरी तत्परे प्रसितासक्ताविष्टार्थोद्युक्त उत्सुकः प्रतीते प्रथिताख्यात वित्तविज्ञातविश्रुताः गुणैः प्रतीते तु कृतलक्षणा हतलक्षणौ इभ्य आढ्यो धनी स्वामी त्वीश्वरः पतिरीशिता अधिभूर्नायको नेता प्रभुः परिवृढोऽधिपः अधिकर्थिः समृद्धः स्यात् कुटुम्बव्यापृतस्तु यः स्यादभ्यागारिकस्तस्मिन् उपाधिश्च पुमानयम् वराङ्गरूपोपेतो यः सिंहसंहननो हि सः निर्वार्यः कार्यकर्ता यः सम्पन्नः सत्त्वसम्पदा अवाचिमूकोऽथ मनोजवसः पितृसन्निभः सत्कृत्यालङ्कृतां कन्यां यो ददाति सकूकुदः लक्ष्मीवान् लक्ष्मणश्रीलः श्रीमान् स्निग्धस्तु वत्सलः स्याद्दयालुः कारुणिकः कृपालुः सूरतः समाः स्वतन्त्रोपावृतस्वैरी स्वच्छन्दो निरवग्रहः परतन्त्रः पराधीनः परवान्नाथवानपि अधीनो निघ्न आयत्तः अस्वच्छन्दो गृह्यकोऽप्यसौ खलपूः स्याद्बहुकरः दीर्घसूत्रश्चिरक्रियः जाल्मो समीक्ष्यकारी स्यात् कुण्ठो मन्दः क्रियासु यः कर्मक्षमोऽलङ्कर्मीणः क्रियावान् कर्मसूद्यतः सकार्मः कर्मशीलो यः कर्मशूरस्तु कर्मठः भरण्यभुः कर्मकरः कर्मकारस्तु तत्क्रियः अपस्नातो मृतस्नातः आमिषाशीतु शौष्कलः बुभुक्षितः स्यात् क्षुधितः जिघत्सुरशनायितः परान्नः परपिण्डादः भक्षको घस्मरोद्मरः आद्यूनः स्यादौदरिकः विजिगीषा विवर्जिते उभौ त्वात्मं भरिः कुक्षिं भरिः स्वोदरपूरके
सर्वान्नीनस्तु सर्वान्न भोजी गृध्नुस्तु गर्धनः लुब्धोऽभिलाषुकस्तृष्णक् समौलोलुपलोलुभौ सोन्मादस्तून्मदिष्णुः स्यात् अविनीतः समुद्धतः मत्ते शौण्डोत्कटक्षीबाः कामुके कमितानुकः कम्रः कामयिताभीकः कमनः कामनोभिकः विधेयो विनयग्राही वचने स्थित आश्रवः वश्यः प्रणेयो निभृतविनीतप्रश्रिताः समाः धृष्टे धृष्णग्वियातश्च प्रगल्भः प्रतिभान्विते स्यादधृष्टे तु शालीनः विलक्षो विस्मयान्विते अधीरे कातरस्त्रस्ते भीरुभीरुकभीलुकाः आशंसुराशंसितरी गृहयालुर्ग्रहीतरी श्रद्धालुश्रद्धया युक्ते पतयालुस्तु पातुके लज्जाशीले पत्रपिष्णुः वन्दारुरभिवादके शरारुर्घातुको हिंस्रः स्याद्वर्धिष्णुस्तु वर्धनः उत्पतिष्णुस्तोत्पतिता अलङ्करिष्णुस्तु मण्डनः भोष्णुर्भविष्णुर्भविता वर्तिष्णुर्वर्तनः समौ निराकरिष्णुः क्षिप्नुः स्यात् सान्द्रस्निग्धस्तु मेदुरः ज्ञाता तु विदुरो विन्दुः विकासी तु विकस्वरः विसृत्वरो विसृमरः प्रसारी च विसारिणी सहिष्णुः सहनः क्षन्ता तितिक्षुः क्षमिता क्षमी क्रोधनोमर्षणः कोऽपि चण्डस्त्वत्यन्तकोपनः जागरूको जागरिता घोर्णितः प्रचलायितः स्वप्नक्षयालुर्निद्रालुः निद्राणशयितौ समौ पराङ्मुखः पराचीनः स्यादवाङप्यधोमुखः देवानञ्चति देवद्र्यङ् विश्वद्र्यङ् विश्वगञ्चति यः सहाञ्चति सध्र्यङ् सः सतिर्यङ् यस्तिरोञ्चति वदो वदा वदो वक्ता वागीशो वाक्पतिः समौ वाचो युक्तिपटुर्वाग्मी वावदूकोऽतिवक्तरी स्याज्जल्पाकस्तु वाचालः वाचाटो बहुगर्ह्यवाक् दुर्मुखे मुखराबद्धमुखौ शक्लः प्रियं वदे लोहलस्यादस्फुटवाक् गर्ह्यवादी तु कद्वदः समौ कुवादकुचरौ स्यादसौम्यस्वरोस्वरः रवणः शब्दनो नान्दीवादीनान्दीकरः समौ जडोज्ञ एडमूकस्तु वक्तुम् श्रोतुमशिक्षिते तूष्णीं शीलस्तु तूष्णीकः नग्नो वासा दिगम्बरे निष्कासितो वकृष्टः स्यात् अपध्वस्तस्तु धिक्कृतः आत्तगर्वोऽभिभूतः स्यात् दापितः साधितः समौ प्रत्यादिष्टो निरस्तः स्यात् प्रत्याख्यातो निराकृतः निकृतः स्याद्विप्रकृतः विप्रलब्धस्तु वञ्चितः मनोहतः प्रतिहतः प्रतिबद्धो हतश्च सः अधिक्षिप्तः प्रतिक्षिप्तः बद्धे कीलितसंयतौ आपन्न आपत्प्राप्तः स्यात् कान्दिशीको भयद्रुतः आक्षारितः क्षारितोऽभिशस्ते सङ्कसुको स्थिरे व्यसनार्तोपरक्तौ द्वौ विहस्तव्याकुलौ समौ विक्लवो विह्वलः स्यात्तु विवशोरिष्टदुष्टधीः कश्यः कशार्हे सन्नद्धे त्वाततायी वधोद्यते द्वेष्ये त्वक्षिगतो वध्यः
शीर्षच्छेद्य इमौ समौ विष्यो विषेणयो वध्यः मुसल्यो मुसलेन यः शिश्विदानो कृष्णकर्मा चपलश्चिकुरः समौ दोषैकदृक्पुरोभागी निकृतस्त्वनृजुः शठः कर्णे जपः सूचकः स्यात् पिशुनो दुर्जनः खलः नृशंसो घातुकः क्रूरः पापो धूर्तस्तु वञ्चकः अज्ञे मूढ यथा जातमूर्खवैधेयबालिशाः कदर्ये कृपणक्षुद्र किं पचानमितं पचाः निःस्वस्तु दुर्विधो दीनः दरिद्रो दुर्गतोऽपि सः वनीयको याचनकः मार्गणो याचकार्थिनो अहङ्कारवानहंयुः शुभंयुस्तु शुभान्वितः दिव्योपपादुका देवाः नृगवाद्याजरायुजाः स्वेदजाः कृमिदंशाद्याः पक्षिसर्पादयोऽण्डजाः उद्भिदस्तरुगुल्माद्याः उद्भिदुद्भिज्यमुद्भिदम् सुन्दरम् रुचिरम् चारु सुषमम् साधुशोभनम् कान्तम् मनोरमम् रुच्यम् मनोज्ञम् मञ्जुमञ्जुलम् तदा सेचनकम् तृप्तेः नास्त्यन्तो यस्य दर्शनात् अभीष्टेभीप्सितम् हृद्यम् दयितम् वल्लभम् प्रियम् निकृष्टप्रतिकृष्टार्वरेफयाप्यावमाधमाः कुपूयकुत्सितावद्यखेटगर्ह्याणकाः समाः मलीमसन्तु मलिनम् कच्चरम् मलदूषितम् पूतम् पवित्रम् मेध्यम् च वीध्रन्तु विमलार्थकम् निर्निक्तम् शोधितम् मृष्टम् निःशोध्यमनवस्करम् असारम् फल्गुशून्यम् तु वशिकम् तुच्छरिक्तके क्लीबे प्रधानम् प्रमुखप्रवेकानुत्तमोत्तमाः मुख्यवर्यवरेण्याश्च प्रवर्हो अनवरार्ध्यवत् परार्ध्याग्रप्राग्रहर प्राग्र्याग्र्याग्रीयमग्रियम् श्रेयान् श्रेष्ठः पुष्कलः स्यात् सत्तमश्चातिशोभने सिरुत्तरपदे व्याघ्रपुङ्गवर्षभकुञ्जराः सिंहशार्दूलनागाद्याः पुंसि श्रेष्ठार्थगोचराः अप्राग्र्यम् द्वयहीने तु अप्रधानोपसर्जने विशङ्कटम् पृथुबृहत् विशालम् पृथुलम् महत् वड्रोरुविपुलम् पीनपीव्नीतु स्थूलपीवरे स्तोकाल्पक्षुल्लकाः सूक्ष्मम् श्लक्ष्णम् दभ्रम् कृशम् तनु स्त्रियाम् मात्रा त्रुटिः पुंसि लवलेशकणाणवः अत्यल्पोल्पिष्ठमल्पीयः कनीयोणीय इत्यपि प्रभूतम् प्रचुरम् प्राज्यम् अदभ्रम् बहुलम् बहु पुरुहूः पुरुभूयिष्ठम् स्फारम् भूयश्च भूरि च परशताद्यास्ते येषाम् परासङ्ख्या शताधिकात् गणनीये तु गणेयम् सङ्ख्याते गणितम् अथ समम् सर्वम् विश्वमशेषम् कृत्स्नम् समस्तनिखिल अखिलानि निःशेषम् समग्रम् सकलम् पूर्णम् अखण्डम् स्यादनूनके घनम् निरन्तरम् सान्द्रम् पेलवम् विरलम् तनु समीपे निकटासन्न सन्निकृष्टसनीडवत् सदेशाभ्याससविध समर्यादसवेशवत् उपकण्ठान्तिकाभ्यर्नाभ्यग्रा अभ्यभितो व्ययम् संसक्ते त्वव्यवहितम् अपदान्तरमित्यपि नेदिष्ठमन्तिकतमम् स्याद्दूरम् विप्रकृष्टकम्
दवीयश्च दविष्ठम् च सुदूरम् दीर्घमायतम् वर्तुलम् निस्तलम् वृत्तम् बन्धुरम् तून्नतानतम् उच्चप्रांशून्नतोदग्रोच्छ्रितास्तुङ्गेऽथ वामने न्यङ्नी च खर्वह्रस्वाः स्युः अवाग्रे वनतानतम् अरालम् वृजिनम् जिह्ममूर्मिमत्कुञ्चितम् नतम् आविद्धम् कुटिलम् भुग्नम् वेल्लितम् वक्रमित्यपि ऋजावजिह्मप्रगुणौ व्यस्ते त्वप्रगुणाकुलौ शाश्वतस्तु ध्रुवो नित्य सदातन सनातनाः स्थास्नु स्थिरतरस्थेयानेकरूपतया तु यः कालव्यापी सकूटस्थः स्थावरो जङ्गमेतरः चरिष्णुजङ्गमचरम् त्रसमिङ्गम् चराचरम् चलनम् कम्पनम् कम्प्रम् चलम् लोलम् चलाचलम् चञ्चलम् तरलम् चैव पारिप्लवपरिप्लवे अतिरिक्तः समधिकः दृढसन्धिस्तु संहतः कर्कशम् कठिनम् क्रूरम् कठोरम् निष्ठुरम् दृढम् जरठम् मूर्तिमन्मूर्तम् प्रवृद्धम् प्रौढमेधितम् पुराणे प्रतनप्रत्नपुरातनचिरन्तनाः प्रत्यग्रोऽभिनवो नव्यः नवीनो नूतनो नवः नूत्नश्च सुकुमारम् तु कोमलम् मृदुलम् मृदु अन्वगन्वक्षमनुगेनुपदम् क्लीबमव्ययम् प्रत्यक्षम् स्यादैन्द्रियकम् अप्रत्यक्षमतीन्द्रियम् एकतानोऽन्यवृत्तिः एकाग्रैकायनावपि अप्येकसर्ग एकाग्र्यः अप्येकायनगतोऽपि सः पुंस्यादिः पूर्वपौरस्त्य प्रथमाद्या अथास्त्रियाम् अन्तो जघन्यम् चरमम् अन्त्यपाश्चात्यपश्चिमाः मोघम् निरर्थकम् स्पष्टम् स्फुटम् प्रव्यक्तमुल्बणम् साधारणम् तु सामान्यम् एकाकीत्वेक एककः भिन्नार्थका अन्यतरः एकस्त्वोऽन्येतरावपि उच्चावचम् नैकभेदम् उच्चण्डम् अविलम्बितम् अरुन्तुदन्तु मर्मस्पृक् अबाधन्तु निरर्गलम् प्रसव्यम् प्रतिकूलम् स्यात् अपसव्यमपष्ठु च वामम् शरीरम् सव्यम् स्यात् अपसव्यम् तु दक्षिणम् सङ्कटम् नातु संबाधः कलिलम् गहनम् समे सङ्कीर्णे सङ्कुलाकीर्णे मुण्डितम् परिवापितम् ग्रन्थितम् सन्दितम् दृब्धम् विसृतम् विस्तृतम् ततम् अन्तर्गतम् विस्मृतम् स्यात् प्राप्तप्रणिहिते समे वेल्लितप्रेङ्खिताधूत चलिताकम्पिताधुते नुत्तनुन्नास्तनिष्ठ्यूताविद्ध क्षिप्तेरिताः समाः परिक्षिप्तम् तु निवृतम् मूषितम् मुषितार्थकम् प्रवृद्धप्रसृतेऽन्यस्त निसृष्टे गुणिताहते निदिग्धोपचिते गूढगुप्ते गुण्ठितरूषिते द्रुतावदीर्णे उद्गूर्णोद्यते काचितशिक्किते घ्राणघ्राते दिग्धलिप्ते समुदक्तोद्धृते समे वेष्टितम् स्याद्वलयितम् संवीतम् रुद्धमावृतम् रुग्णम् भुग्नेऽथ निशित क्ष्णुतशातानि ते जिते स्याद्विनाशोन्मुखम् पक्वम् ह्रीणह्रीतौ तु लज्जिते वृत्ते तु वृतव्यावृत्तौ संयोजित उपाहितः प्राप्यम् गम्यम् समासाद्यम् स्यन्नम् ह्रीणम् स्नुतम् श्रुतम् सङ्गूढः स्यात् कलितोऽवगीतः ख्यातगर्हणः विविधः स्यात् बहुविधः
नानारूपः पृथग्विधः अवरीणोऽधिकृतश्च अप्यवध्वस्तोऽवचूर्णितः अनायासकृतम् फाण्टम् स्वनितम् ध्वनितम् समे बद्धे सन्दानितम् मूतमुद्दितम् सन्दितम् सितम् निष्पक्वे क्वथितम् पाके क्षीराज्यहविषाम् श्रुतम् निर्वाणो मुनिवह्न्यादौ निर्वातस्तु गते निले पक्वम् परिणते गूनम् हन्ने मीढन्तु मूत्रिते पुष्टे तु पुषितम् सोढे क्षान्तमुद्वान्तमुद्गते दान्तस्तु दमिते शान्तः शमिते प्रार्थितेऽर्दितः ज्ञप्तस्तु ज्ञपिते छन्नः छादिते पूजितेऽञ्चितः पूर्णस्तु पूरिते क्लिष्टः क्लिशिते वसिते सितः पृष्टप्लुष्टोषिता दग्धे तष्टत्वष्टौ तनूकृते वेधितच्छिद्रितौ विद्धे विन्नवित्तौ विचारिते निष्प्रभे विगतारोकौ विलीने विद्रुतद्रुतौ सिद्धे निर्वृत्तनिष्पन्नौ दारिते भिन्नभेदितौ ऊतम् स्यूतमुतञ्चेति त्रितयम् तन्तुसन्तते स्यादर्हिते नमस्यित नमसितमपचायितार्चितापचितम् वरिवसिते वरिवस्यितम् उपासितम् चोपचरितम् च सन्तापितसन्तप्तौ धूपितधूपायितौ च दूनश्च हृष्टे मत्तस्तृप्तः प्रह्लन्नः प्रमुदितः प्रीतः छिन्नम् छातम् लूनम् कृत्तम् दातम् दितम् छितम् वृक्णम् स्रस्तम् ध्वस्तम् भ्रष्टम् स्कन्नम् पन्नम् च्युतम् गलितम् लब्धम् प्राप्तम् विन्नम् भावितमासादितम् च भूतम् च अन्वेषितम् गवेषितम् अन्विष्टम् मार्गितम् मृगितम् आर्द्रम् सार्द्रम् क्लिन्नम् तमितम् स्तिमितम् समुन्नमुत्तम् च त्रातम् त्राणम् रक्षितमवितम् गोपायितम् च गुप्तम् च अवगणितमवमतावज्ञातेवमानितम् च परिभूते त्यक्तम् हीनम् विधुतम् समुज्झितम् धूतमुत्सृष्टे उक्तम् भाषितमुदितम् जल्पितमाख्यातमभिहितम् लपितम् बुद्धम् बुधितम् मनितम् विदितम् प्रतिपन्नमवसितावगते ऊरीकृतमुररीकृतमङ्गीकृतमाश्रुतम् प्रतिज्ञातम् सङ्गीर्णविदित संश्रुतसमाहितोपश्रुतोपगतम् ईलितशस्तपणायित पनायितप्रणुतपणित पनितानि अपि गीर्णवर्णिताभिष्टुतेडितानि स्तुतार्थानि भक्षितचर्वितलीढप्रत्यवसित गिलितस्वादितप्सातम् अभ्यवहृतान्नजग्धग्रस्तग्लस्ताशितम् भुक्ते क्षेपिष्ठक्षोदिष्ठप्रेष्ठवरिष्ठस्थविष्ठ बंहिष्ठाः क्षिप्रक्षुद्राभीप्सितपृथुपीवर बहुलप्रकर्षार्थाः साधिष्ठद्राघिष्ठस्फेष्ठ गरिष्ठह्रसिष्ठ वृन्दिष्ठाः बाढव्यायत बहुगुरुवामन वृन्दारकातिशये इति विशेष्य निघ्नवर्गः। अथ सङ्कीर्णवर्गः प्रकृतिप्रत्ययार्थाद्यैः सङ्कीर्णे लिङ्गमुन्नयेत् कर्मक्रिया तत्सातत्ये गम्ये स्युरपरस्पराः साकल्यासङ्गवचने
पारायणतुरायणे यदृच्छास्वैरिता हेतुशून्यात्वास्थाविलक्षणम् शमथस्तु शमः शान्तिः दान्तिस्तु दमथो दमः अवदानम् कर्मवृत्तम् काम्यदानम् प्रवारणम् वशक्रियासम्पननम् मूलकर्म तु कार्मणम् विधूननम् विधुवनम् तर्पणम् प्रीणनावनम् पर्याप्तिः स्यात् परित्राणम् हस्तवारणमित्यपि सेवनम् सीवनम् स्यूतिः विदरस्फुटनम् भिदा आक्रोशनमभीषङ्गः संवेदो वेदनानना सम्मूर्च्छनमभिव्याप्तिः याच्ञाभिक्षार्थनार्दना वर्धनम् छेदनेऽथ द्वे आनन्दनसभाजने आप्रच्छन्नमथाम्नायः सम्प्रदायः क्षये क्षिया ग्रहे ग्राहो वशः कान्तौ रक्ष्णस्त्राणे रणह्वणे व्यधो वेधे पचापाके हवोहूतौ वरो वृतौ वोषः प्लोषे नयो नाये ज्यानिर्जीर्णौ भ्रमो भ्रमौ स्फातिर्वृद्धौ प्रथाख्यातौ स्पृष्टिः पृक्तौ स्नवस्रवे येधा समृद्धौ स्फुरणे स्फुरणा प्रमितौ समा प्रसूतिः प्रसवेश्च्योते प्राघारः क्लमथः क्लमे उत्कर्षोऽतिशये सन्धिः श्लेषे विषय आश्रये क्षिपायाम् क्षेपणम् गीर्णिः गिरौ गुरणमुद्यमे उन्नाय उन्नये श्रायः श्रयणे जयने जयः निगादो निगदे मादः मद उद्वेग उद्भ्रमे विमर्दनम् परिमलः अभ्युपपत्तिरनुग्रहः निग्रहस्तद्विरुद्धः स्यात् अभियोगस्त्वभिग्रहः मुष्टिबन्धस्तु सङ्ग्राहः डिम्बे डमरविप्लवौ बन्धनम् प्रसितिश्चारः स्पर्शस्पृष्टोपतप्तरी निकारो विप्रकारः स्यात् आकारस्त्विङ्ग इङ्गितम् परिणामो विकारो द्वे समे विकृतिविक्रिये अपहारस्त्वपचयः समाहारः समुच्चयः प्रत्याहार उपादानम् विहारस्तु परिक्रमः अभिहारोऽभिग्रहणम् निर्हारोऽभ्यवकर्षणम् अनुहारोऽनुकारः स्यात् अर्थस्यापगमे व्ययः प्रवाहस्तु प्रवृत्तिः स्यात् प्रवहो गमनम् बहिः वियामो वियमो यामः यमः संयाम संयमौ हिंसाकर्माभिचारः स्यात् जागर्या जागराद्वयोः विघ्नोऽन्तरायः प्रत्यूहः स्यादुपघ्नोऽन्तिकाश्रये निर्वेश उपभोगः स्यात् परिसर्पः परिक्रिया विधुरन्तु प्रविश्लेषे अभिप्रायश्छन्द आशयः संक्षेपणम् समसनम् पर्यवस्था विरोधनम् परिसर्या परीसारः स्यात् आस्यात्वासनास्थितिः विस्तारो विग्रहो व्यासः स च शब्दस्य विस्तरः संवाहनम् मर्दनम् स्यात् विनाशः स्याददर्शनम् संस्तवः स्यात् परिचयः प्रसरस्तु विसर्पणम् नीवाकस्तु प्रयामः स्यात् सन्निधिः सन्निकर्षणम्